श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीसुदर्शनाष्टके तृतीयश्लोकः। अत्र सुदर्शनस्य आश्रितविरोधिनां निरसनसामर्थ्यमुक्तम्। अत्रापि प्रथमपादत्रये षट् शब्देषु सुदर्शनसूरेः विविधगुणाः प्रतिपाद्यन्ते निजपदप्रीतसद्गण इत्यादिना। आदौ प्रत्येकं पदस्य पदशः अर्थं दृष्ट्वा समस्तपदेन प्रतिपादितम् अर्थमपि परिशीलयामः वयम्। अत्र शार्ङ्गमिति आयुधं स्तुतमिव। निजपदप्रीतसद्गणा निरुपधिस्फीतषड्गुणा निगमनिर्व्यूढवैभवा निजपरव्यूहवैभवा हरिहयद्वेषिधारणा हरपुरप्लोषकारणा जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। निजपदप्रीतसद्गण, निज आत्मीयनित्ययोः अर्थात् निजशब्दस्य आत्मनः अथवा स्वस्य इत्येको अर्थः। नित्यः परिणामरहितः सर्वदा विद्यमानः इत्यपि भावः वर्तते अस्य शब्दस्य। पुनः पदशब्दस्य पादम् इत्येको अर्थः। पदे पदे इति यत्र उच्यते तत्र पदशब्दस्य पादम् इत्यर्थः। तथा स्थानम् इत्येको अर्थः। यथा ब्रह्मपदं मोक्षपदम् इत्यादिषु तत्स्थानम् इति तत्पदवी इति भावः। अत्र द्विधापि अर्थः सङ्गच्छते। निजपदप्रीतसद्गण, स्वस्य पादे प्रीताः इच्छुकाः अर्थात् स्वाश्रितजनाः भक्ताः, तेषां सज्जनानां गणः सद्गणः। श्रीसुदर्शने ये आश्रयं गच्छन्ति ते इत्यर्थः। अपि च मोक्षपदे मोक्षं प्राप्तुम् इच्छन्ति ये मुमुक्षवः तादृशसज्जनानां गणः इत्यपि अर्थः अत्र वर्ण्यते। निरुपधिस्फीतषड्गुण, निरुपधिः उपाधिरहितः निरुपधिः। निरुपधि स्वाभाविकः न कृत्रिमः इत्यर्थः। स्फीताः, स्फीताः परिपूर्णाः सम्पूर्णाः। गुणाः ज्ञानबलैश्वर्यादि षड्गुणाः, ज्ञान बल ऐश्वर्य शक्ति तेज तेजस्विता इत्यादि षड्गुणाः। पूर्वपदे सद्गण, अत्र षड्गुण इति शब्दालङ्कारः अत्र स्वरसः। आहत्य ज्ञान बलैश्वर्यादि षड् सद्गुणाः स्फीताः परिपूर्णाः यस्मिन् इति फलितार्थो भवति। अत्र अवधेयं यद्यपि इमे गुणाः साक्षात् भगवतः एव ब्रह्मविद् ब्रह्मैव भवति इत्युक्तरीत्या अयं नित्यसूरिरपि षड्गुणसमावेशः इति स्वीकर्तुं शक्यते। अनन्तरपदं निगमनिर्व्यूढवैभव, निगमाः वेदाः तैः निर्व्यूढं प्रख्यापितं संस्थापितं वैभवं माहात्म्यं यस्य सः तस्य सम्बुद्धिः, वेदप्रतिपादिता यस्य प्रसिद्धिः इत्यर्थः गम्यते। निजपरव्यूहवैभव, आत्मीयपरव्यूहयोः रूपं यस्य सः, भगवतः परव्यूहत्वधर्मः सुदर्शनस्यापि वर्तते इति अत्र प्रतिपादितम्। हरिहयद्वेषिधारण, हरिहयः इन्द्रः। हरिशब्दस्य भाषायां सिंहः, सर्प, वानरादि जन्तवः, शुक, मयूरादि पक्षिविशेषाः, विष्णु इन्द्र ब्रह्मादिदेवाः, पिङ्गल, हरिद्वर्ण, पीतवर्णादि वर्णविशेषाः इति नैकार्थाः वर्तन्ते अस्य शब्दस्य हरिरिति। अत्र हरिहय शब्देन
इन्द्रः इति अर्थः ग्राह्यः। हरिद्वर्णाः हयाः यस्य सः, हयः नाम अश्वः, हरिद्वर्णाः अश्वाः यस्य सः हरिहयः, पीत अथवा सुवर्णवर्णयुक्ताः अश्वाः यस्य तस्य सम्बुद्धिः। तादृशस्य इन्द्रस्य द्वेषिणः शत्रवः तेषां धारण खण्डनसामर्थ्यं यस्य सः। हरपुरप्लोषकारण, हरः शिवः, तस्य पुरी तस्य नगरी काशी, वाराणसी, तस्य प्लोषणं, प्लोषणं नाम दाहनं, कारण तत् कारितवान् योऽयम् इत्यर्थः। विष्णुपुराण हरिवंशादि ग्रन्थेषु कश्चन पौण्ड्रकवासुदेवः इति तस्य चरित्रमुच्यते। कृष्णावतारकाले श्रीकृष्णः स्वयं परब्रह्म इति सर्वे जानन्ति स्म। किञ्च कश्चन पौण्ड्रक इति दुष्टः अहमेव कृष्णः, वसुदेवस्य पुत्रः वासुदेवः इति स्वयम् उद्घोष्य कृष्णस्य नाम रूप वेशभूषादिभिः तम् अनुकरोति स्म इति। तस्य आरवारः कालान्तरे समधिकः जातः। तस्य संहाराय संरचितां कृत्यामपि संहृत्य तस्य राज्यस्य राजधानी काशीपुरी वाराणसीं दग्धवान् आसीत् स्वप्रभावेन सुदर्शनः स्वयम्। अस्यैव प्रस्तावः हरपुरप्लोषकारण इत्यनेन करोति कविरत्र। तात्पर्यं तावत् स्वाश्रितजनविरोधिनां निरसन ज्ञानबलैश्वर्यादिसद्गुणाः स्वाभाविकाः यस्मिन् तादृश वेदप्रतिपाद्ययोग्यं वैभवं यस्य तस्य सम्बुद्धिः, निजपरव्यूहयोः वैभवं यस्य इन्द्रशत्रुहन्ता काशीनगरदाहकारक हे सुदर्शन जयोस्तु ते इति अस्य श्लोकस्य अर्थः। निगमान्तमहादेशिकाय नमः। निजपदप्रीतसद्गना निरुपधिस्फीतषड्गुणा निगमनिर्व्यूढवैभवा निजपरव्यूहवैभवा हरिहयद्वेषिधारणा हरपुरप्लोषकारणा जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। निजपदप्रीतसद्गना निरुपधिस्फीतषड्गुणा निगमनिर्व्यूढवैभवा निजपरव्यूहवैभवा हरिहयद्वेषिधारणा हरपुरप्लोषकारणा जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना।